ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో శ్రీ మంగళ గౌరీ స్తోత్రం. ఓం దేవి త్వదీయ చరణాంబుజరేణు గౌరీ భాలస్థలిం వహతి యః ప్రణతి ప్రవీణః జన్మాంతరేపి రజనీకరచారులేఖా तां गौरयत्यतितरां किल तस्य पुंसः. श्रीमङ्गले सकलमङ्गलजन्मभूमे श्रीमङ्गले सकलकल्मषतूलवह्ने श्रीमङ्गले सकलदानवदर्पहन्त्री श्रीमङ्गले अखिलमिदं परिपाहि विश्वम्. विश्वेश्वरी त्वमसि विश्वजनस्य कर्त्री त्वं पालयिष्यसि तथा प्रलयेऽपि हन्त्री. त्वन्नामकीर्तनसमुल्लसदच्च पुण्या स्रोतस्विनी हरति पातककूलवृक्षान्. मातर्भवानी भवती भवतीव्रदुःखसंहारहारिणी शरण्यमिहास्ति नान्या. धन्यास्त एव भुवनेषु त एव मान्या येषु स्फुरेत्तव शुभः करुणाकटाक्षः. ये त्वां स्मरन्ति सततं सहजप्रकाशां काशीपुरीस्थितिमतीं नतमोक्षलक्ष्मीं. तान् संस्मरेत् स्मरहरो धृतशुद्धबुद्धीन् निर्वाणरक्षणविचक्षणपात्रभूतान्. मातस्तवाङ्घ्रियुगलं विमलं हृदि स्थं यस्यास्ति तस्य भुवनं सकलं करस्थं. यो नाम तेजयेति मङ्गलगौरि नित्यं सिद्ध्यष्टकं न परिमुञ्चति तस्य गेहं. त्वं देवि वेदजननी प्रणवस्वरूपा गायत्र्यसि त्वमसि वै द्विजकामधेनुः. त्वं व्याहृतित्रयमिह अखिलकर्मसिद्ध्यै स्वाहा स्वधासि सुमनः पितृतृप्तिहेतुः. गौरी त्वमेव शशिमौलिनिवेधसि त्वं सावित्र्यसि त्वमसि चक्रिणि चारुलक्ष्मीः. काश्यां त्वमस्य मलरूपिणि मोक्षलक्ष्मीः. त्वं मे शरण्यमिह मङ्गलगौरिमातः. स्तुत्वेति तां स्मरहरार्धशरीरशोभां श्रीमङ्गलाष्टकमहास्तवनेन भानुः. देवीं च देवमसकृत्परितः प्रणम्य तूष्णीं बभूव सविता शिवयोः पुरस्तात्. इति श्रीस्कान्दपुराणे काशीखण्डे रविकृतश्रीमङ्गलगौरीस्तोत्रं सम्पूर्णम्. ఓం శ్రీ మాత్రే నమః. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ లైక్, షేర్, కామెంట్. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.